मीनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। प्रौत्रादन्तीतराणि पुण्यैर्महर्षिभिरहरिदिवं तोष्पञ्जमानोष्टगुणो विनिर्जयतोत्तरे। सूत्रकृतंत प्रकरणे उद्घनो अत्याधानम् इति सूत्रपर्यन्तम् अस्माभिः दृष्टम्। उद्घनो अत्याधानम् इति अस्ति सूत्रम्। तत्र अत्याधानम् उपरि स्थापनं यस्मिन् काष्ठे अन्यानि काष्ठानि स्थापयित्वा तक्षन्ते तदुद्घनः अधिकरणे अप् इति अस्ति। तावत्पर्यन्तं वयं ह्यः चर्चितवन्तः। इतः वयम् अग्रे गच्छामः। प्रकरणे अग्रिमं सूत्रम् अनुधातु एव विषयः। अपखनो अंगम इति अग्रिमं सूत्रम्। अपखनो अंगम इति अस्ति। अंगम इति शरीरावयवः। अंगम इत्यस्य अत्र शरीरावयवः इत्यर्थः स्वीकरणीयः। कारण अंगसंज्ञा अपि अस्ति व्याकरणशास्त्रे। तस्मात् तद् नास्ति इति दर्शयितुम् अंगम इति शरीरावयवः इति उक्तम्। स च इह न सर्वः किंतु पाणिः पादश्च इत्याहुः। व्याख्यानतः विशेष प्रतिपत्ति। व्याख्यानतो विशेष प्रतिपत्ति। अत्र अंगम इत्युक्ते शरीरस्य सर्वाणि अंगानि अत्र विवक्षितानि न। अंगमिति स च इह शरीरावयवः अपि कः अवयवः अत्र विवक्षितः? पाणिः पादः च। पाणिः पादः च इत्याहुः इति उक्तम्। अर्थात् अंगम शरीरावयवः स च इह न सर्वः किंतु पाणिः पादश्च इत्याहुः। करणे अप् अपघातो अन्यः इति तत्र प्रत्युदाहरणं दत्तमस्ति। अपखनः इति अस्ति। सिद्धान्तकौमुद्यां पश्यामः तत्र एवं दत्तमस्ति। अपखनः अनन्तरम् अंगम् इति दत्तम्। तत्र पश्यतु सूत्रार्थः कथं दत्तः इति। अपपूर्वस्य हन्तेः अपखनः इति निपात्यते। अत्र निपातनं क्रियते। किं निपात्यते? अपपूर्वस्य हनुधातोः अपखनः इति निपात्यते। अंगं चेत् तद्भवति शरीराङ्गविवक्षायाम्। अंगविवक्षायाम् इत्युक्ते तत्र सिद्धान्तकौमुद्यां विवरणं दत्तं। शरीरावयवः तु पाणिः पादौ एव, पाणिः पादौ एव अत्र विवक्षितः। अन्यत् इति अंगं चेत् तद्भवति इति। अपपूर्वस्य हन्तेः अपघनः इति शब्दः अत्र निपात्यते। तत्र पश्यतु अत्र सूत्रार्थः अत्र अंगं वाच्यं चेत् अपपूर्वात् हन्तेः अप् इति मनोरमा। अंगं वाच्यं चेत् अपपूर्वात् हन्तेः अप् अस्य घत्वे च अपखन इति निपात्यते इति। अपहन इति भवति, अप् भवति चेत् हनुधातु हकारस्य स्थाने हकारः निपात्यते। एवं तत्र प्रक्रिया। अप इति अवयव, अप इति उपसर्गः। अप इति उपसर्गे अनन्तरं हनुधातु भवति। अप् प्रत्ययः अ, तर्हि मिलित्वा अप हन इति भवति। तर्हि अनेन सूत्रेण हकारस्य निपातः क्रियते खकारस्य। तर्हि अप
घ इति भवति, अपघन इति भवति। पश्यतु, तस्मात् सुप्रत्यये रुक्ते विसर्गे अपघनः इति तस्य वाक्यशब्दः। अपहन्यते अनेन इति अपघनः। हस्तेन पादाभ्यां किमपि अपहननं कर्तुं शक्नोति खलु, यत्किमपि आगच्छति तं दूरीकर्तुं पादाभ्यामपि शक्यते, पाणिभ्यामपि शक्यते। तस्मादेव तत्र करणार्थे अपहन्यते अनेन इति करणार्थे अस्ति। अपहन्यते अनेन इति अपघनः इति शब्दः। अपहन्यते अनेन इति अपघनः इति तस्य शब्दस्य व्युत्पत्तिः भवति। एवं तत्र अस्ति अपघनः। यदि सः अर्थः नास्ति तर्हि अपघातो अन्यः इति। शरीरावयवः तथा पाणिपादः, पाणिपादरूप भिन्न तदितर, अर्थात् शरीरावयव पाणिपादरूप इतर अर्थग्रहणं यदि भवति तत्र अयम् इदं निपातनं न भवति। तत्र तु खञ्ञप्रत्ययः भवति, हकारस्य कुत्वं भवति, उपधावृद्धिः भवति, नकारस्य तकारादेशः भवति, अपघातः इति रूपं भवति। अपघातः इति एक्सिडेण्ट् इत्यर्थे अपघातः इति शब्दः भवति। तत्र अयमर्थः नास्ति। कः अर्थः? पाणिपादरूप अर्थः नास्ति। तत्र अस्माभिः पूर्वं यत् प्रक्रिया दृष्टा तत्सर्वम् अत्र अस्माभिः स्मर्तव्यम्। किं हो हन्तेर्निणिन्नेषु इति अस्माभिः दृष्टं, हकारस्य स्थाने कुत्वं, तर्हि तदनन्तरं पुनः हनस्तो अचिन्नलोः इति सूत्रेण तत्र नकारस्य स्थाने तकारादेशः। एतद्द्वयमपि वयं ह्यः दृष्टवन्तः। यदा तत्र किं रूपं दृष्टवन्तः तदा घातः इति रूपं दृष्टवन्तः। तत्र अत्र एवमेव अपघातः इति भवति। अपहन अन्य सर्वं यदा ह्यः वयं दृष्टवन्तः तं रूपम् एकवारं पुनः भवन्तः पश्यन्तु। तत्र घातः इति रूपं कृतवन्तः वयं, तद्वत् अत्रापि प्रक्रिया भवेत् इत्यर्थः। तर्हि तत्र एतस्मिन् विषये तावदेव वक्तव्यमस्ति। इदं सूत्रं अत्यन्तं सामान्यं। पश्यतु, अपघनो अङ्गम्, अङ्गं शरीरावयवः, स च इह न सर्वः किन्तु पाणिः पादश्च इत्याहुः। करणार्थे अप् प्रत्ययः भवति इत्यर्थः। करणार्थः अस्ति अपहन्यते अनेन इति करणार्थः। अनेन इति करणार्थं द्योतयति। एवं तदस्ति। तदनन्तरं वयम् अग्रे गच्छामः। हरणे अयोविदृषु इति अग्रिमं सूत्रं करणार्थकम्। अनेन सर्वम् अकर्तरि च संज्ञायाम् इति चलति, अर्थात् कर्तृभिन्ने कारके इति अस्ति। तर्हि करणे अयोविदृषु इति अग्रिमं सूत्रम्। तत्र करणे अनन्तरम् अयोविदृषु, अयः च विश्च दृश्च, अयः च विश्च दृश्च किं भवति? अयो विद्रयः इति सिद्धरूपम्। किमस्ति? अयः च विश्च दृश्च तेषाम् इतरेतरयोगद्वन्द्वः अयोविद्रयः। तेषु अयोविदृषु, विदृषु इति तत्र तस्य विग्रहवाक्यम्। अयोविदृषु तत्र पूर्वपदमस्ति। एतत् सर्वम् आयः इति पूर्वपदं भवति चेत्, अथवा वि इति पूर्वपदं भवति, अथवा द्रु इति पूर्वपदं भवति चेत् तदेव अयोविदृषु इति उक्तं। करणे अर्थे हन् धातोः अप् स्यात्, घनादेशश्च इति उक्तं। तत्र अप् इति अनुवर्तते, अप् इति अनुवर्तते। तत्र हन्तेः इति हन् धातोः हनः इति अनुवर्तते। ऋतोरप् हनः, हनश्च वधः कृत्, अन्य सर्वं यथा पूर्वं
प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरि च कारके संज्ञायाति। अनः इति अनुवर्तते। अयस् वि दृ इत्येतेषु उपपदेषु हन्तेः धातोः करणे कारके अप् प्रत्ययः भवति, घनादेशश्च इति उक्तं। तत्र घनः इति आदेशः भवति, तत्र घनादेशश्च भवति इति उक्तं। तत्र एवमस्ति, हनः इति अनुवर्तते इत्युक्तम् अयस् वि दृ इत्येतेषु उपपदेषु हन् धातुः करणे कारके अप् प्रत्ययः भवति, घनादेशः भवति। अयो हन्यते अनेन इति अस्ति। अयो हन्यते अनेन इति अयोघनः इति उदाहरणम्। अयोघनः इति अयोघनः, विघनः, द्रुघनः इति सर्वे आयुधविशेषाः। अयोघनः इत्युक्ते यदा वयं यदा हैमर् इति वदामः, हतौडि हैमर्, तदस्ति अयोहनः। तस्य लोहं तत्र मारयति इत्यर्थे तद् तस्य उपरि यदा यदा तस्मिन् अर्थे अयोघनः इति प्रयोगः भवति। अयोघनः इत्युक्ते हैमर्। विघनः इत्युक्तेपि तदपि हैमर् इत्यर्थे तस्य प्रयोगः, हथौडा। तत्र विघ्नः अनन्तरम् अयोघनः इति अस्ति। तत्र प्रक्रिया पूर्ववदेव अस्ति। हन् धातु, हन् धातोः तत्र किं भवति, हन् धातु, हन् धातोः अप् प्रत्ययः भवति। अनन्तरं तत्र पूर्वमस्ति, तस्य हन् धातोः पूर्वमस्ति अयस् इति अस्ति। एकक्षणम्, अयस् इति अस्ति। अयस् इति उपपदपूर्वक हन् धातु, तस्मात् अप्रत्ययः तत्र करणे इति अनेन सूत्रेण हन् धातु तत्र हन् धातोः अप्रत्ययः भवति। तदनन्तरं पुनः अप् प्रत्ययः भवति। अनन्तरं किं भवति, तत्र घन इत्यस्य खन आदेशः अपि भवति। अप् प्रत्ययः धातोः स्थाने खन आदेशः। तर्हि अयस् अयस् इति शब्दः भवति। अयस् इति अस्ति, तस्मात् खन इति भवति। अनन्तरम् एवं भवति, अयस् घन इति भवति। अर्थात् हन् आ, तस्य स्थाने खन आदेशः, अकारः खन आ, अयस् खन आ इति भवति। तत्र किं भवति, अयसः घनः इति समासः। तत्र अयसः घनः इति समासः उपपदसमासः। अयसः घनः, अयस् घनः इति अस्ति। तस्मात् पुनः एतस्य ऋत्वे अनन्तरं तत्र उक्त्वे अनन्तरं गुणे अयोघनः इति भवति। तत्र ससजुषो रुः इति ऋत्वं भवति। ऋत्वं भवति चेत् आ य ऋ इति भवति, घन इति भवति। तस्य पुनः किं भवति, रेफस्य उत्वं भवति हसिच इति सूत्रेण। तर्हि तत्र अ य उ अनन्तरं घन इति भवति। तदनन्तरं तत्र उकारस्य तत्र आ य उ आ उ गुणे किं भवति, तत्र अ यो घन इति भवति। तस्मात् प्रत्ययरुत्ते विसर्गे अयोघनः इति रूपं भवति। अयोघनः, ससजुषोरुः इति ऋत्वं, तत्र हसिच इति सूत्रमस्ति। हसिच इति सूत्रेण उत्वं भवति, तदनन्तरं गुणः भवति। तर्हि अयोघनः इति एकं रूपं भवति। अयः हन्यते अनेन इति अयोघनः। अयः हन्यते अनेन,
हयः अन्यते अनेन इति अयोघनः इति रूपं तत्र विशेषेण हन्यते अनेन विशेषेण हन्यते अनेन इति विशेषेण हन्यते अनेन इति विघनः विशेषेण हन्यते अनेन इति विघनः इति रूपं भवति विघ्नः इत्युक्ते स एव अर्थः वि उपसर्गपूर्वक हनुधातु तत्र विघन इति शब्दः तत्र तत्र प्रक्रिया इत्यादिकं किमपि विशेषतया वक्तव्यं नास्ति वि हन आ वि हन आ हन इत्यस्य स्थाने वि हन आ अप् प्रत्ययः अनेन सूत्रेण अनन्तरं हन इत्यस्य स्थाने घन आदेशः तर्हि वि हन आ वि घन आ विघन तस्मात् सुप्रत्ययरुक्ते विसर्गे विघनः इति रूपं भवति द्रुघनः द्रुः हन्यते अनेन द्रुः वृक्षः द्रुः नाम वृक्षः द्रुः हन्यते अनेन इत्युक्ते वृक्षो हन्यते अनेन द्रुघनः द्रुघनः नाम एक्स् कुराडि एक्स् इति वदति द्रुघनः इति अस्ति वृक्षः हन्यते अनेन इति द्रुः हन्यते अनेन इति द्रुपूर्वक हनुधातु द्रुपूर्वक हनुधातोः करणे अयो विद्रुषु इति सूत्रेण करणार्थे अप् प्रत्ययः हन आ द्रु हन आ अनन्तरं हन इत्यस्य स्थाने अनेनैव सूत्रेण घन आदेशः तर्हि द्रु घन आ द्रुघन इति भवति द्रुघन इति भवति सुप्रत्ययरुक्ते विसर्गे द्रुघनः इति भवति द्रुघनः द्रुघण इत्येके इति तत्र अस्ति द्रुघण इति नत्वं केचन नत्वम् अपि तत्र कथयन्ति तदेव तत्र द्रुघण इत्येके द्रुघण इत्येके इत्युक्ते केषाञ्चन आचार्याणां मते तत्र पूर्वपदा संज्ञायाम् अगः इति सूत्रेण नत्वं भवति इति अस्ति पूर्वपद संज्ञायाम् अगः इति नत्वे द्रुघणः इति केषाञ्चन आचार्यां द्रुघणः इति तत्र नत्वं न भवति केषाञ्चन आचार्याणां मते तत्र नत्वम् अस्ति इति रूपद्वयं द्रुघणः इत्यपि रूपमस्ति द्रुघणः इत्यपि रूपमस्ति उभयतापि तस्य प्रसिद्धिः अस्ति इत्यर्थः उभयतापि रूपस्य उच्चारणं चलति अतः आचार्याणां मतभेदः तत्र अस्ति तदनुसारं तत्र केचन अङ्गीकुर्वन्ति तं वेदं केचन न अङ्गीकुर्वन्ति इति द्रुघणः इत्यपि रूपमस्ति द्रुघणः इत्यपि रूपमस्ति इदानीं पुनः एवमस्ति संज्ञा एषा कुठारस्य इति अस्ति संज्ञा एषा कुठारस्य इति अर्थात् तत्र पूर्वपदसंज्ञायाम् अगः इति नत्वम् एषा कुठारस्य संज्ञा अस्ति पुनः द्रुः वृक्षः इति तस्य विवरणं दत्तं द्रुः इत्युक्ते अत्र कस्मिन् अर्थे प्रयुज्यते द्रुः इत्युक्ते द्रुः वृक्षः इति तत्र उक्तमस्ति एतदेव तत्र सिद्धान्तकौमुदी बालमनोरमा अयस् किं किमस्ति अयस् वि द्रु येषां द्वन्द्वः द्रुघन इति असंज्ञात्वात् पूर्वपदा संज्ञायामकः इति न नत्वम् इति भावः संज्ञात्वं मते आह कारण यदि असंज्ञा इति पक्षं स्वीकुर्मः चेत् तत्र किं नत्वं न भवति संज्ञात्वे द्रुघण इति केचन आचार्याः संज्ञात्वम् अङ्गीकुर्वन्ति केचन आचार्याः संज्ञात्वं न अङ्गीकुर्वन्ति कारण संज्ञा अस्ति चेदेव नत्वं भवति अन्यथा नत्वं न भवति पूर्वपदा संज्ञायाम् अगः इति अस्ति संज्ञा भवति चेत् तत्र नत्वं भवति अन्यथा न भवति तावदेव तस्य विवरणम् अस्ति तावत् विवरणं
तत्र करणे अयोविद्रुषु इति तत् सूत्रम्। करणे अयोविद्रुषु तर्हि अपघनो अङ्गम् इति हन् धातोः विषयः प्रतिपादितः। करणे अयोविद्रुषु इति इदं सूत्रं समाप्तं। तत्र इतोपि हन् धातोः विषये अग्रिमं सूत्रं स्तम्भे कच। स्तम्भे कच इति सूत्रम्। स्तम्भे स्तम्भ उपपदे हन् धातोः करणार्थे अप् प्रत्ययः भवति। कः स्यात् ककारादेशः अपि भवति। तत्र किं किं भवति? स्तम्भधातु हन् धातोः करणे कप् प्रत्ययः भवति, अप् प्रत्ययः भवति, पक्षे अप् प्रत्यय परे हन् धातोः खनादेशः अपि भवति इत्यर्थः। तेन तत्र रूपद्वयं तत्र भवति, रूपत्रयं तत्र भवति। किं किं भवति? कप् प्रत्यय पक्षे एकं रूपं भवति, अप् प्रत्यय पक्षे एकं रूपं भवति, पुनः तयोः मध्ये खनादेश पक्षः खनादेश अभाव पक्षः इति आहत्य रूपत्रयं भवति। कारणं तत्र खनादेशः खनादेश अभावः इति उभयता अस्ति। स्तम्भघ्नः स्तम्भघनः स्तम्भघातः इति रूपं भवति। एवं तत्र स्तम्भघातः इत्यपि रूपं भवति। अन्यप्रत्ययः भवति चेत् स्तम्भघातः भवति। छन् प्रत्ययः अप् प्रत्ययः भवति, कप् प्रत्ययः भवति चेत् स्तम्भघ्नः स्तम्भघनः इति। वयम् एकैकं रूपं पश्यामः। सूत्रार्थः तु स्पष्टः अस्ति, तेन तत्र विवरणस्य अधिकापेक्षा नास्ति। स्तम्भे कच तत्र करणे हनः इति अनुवर्तते, स्तम्भशब्दे उपपदे करणे कारके हन्देः कः प्रत्ययः भवति, चकाराद् अप् च तत्र खनादेशः इति काशिका। काशिकार्थः स्पष्टः। स्तम्भशब्दे उपपदे करणे कारके हन्देः कः प्रत्ययः भवति, चकाराद् अप् च तत्र खनादेशः च। एतावत् तस्य विवरणमस्ति। अम्ब शब्द उपपदे हन् धातुः करणार्थे कप् प्रत्ययः भवति, अप् प्रत्ययः अपि भवति, वैकल्पिकमस्ति। अप् प्रत्यये परे हन् धातोः खनादेशः अपि विकल्पेन भवति। अप् प्रत्यये परे कप् प्रत्यये परे तु नास्ति। तर्हि एकैकं वयं पश्यामः। तत्र यदा एतदेकमस्ति स्तम्भघ्नः इति, स्तम्भः इति अत्र वस्तुतः तृणम् इत्यर्थे स्तम्भः इति शब्दस्य प्रयोगः। स्तम्भघ्नः इत्युक्ते वयं जानीमः तृणानां कर्तनार्थं यद् उपकरणं भवति तत् स्तम्भघ्नः इत्युच्यते। तृणानां कर्तनं यत् करोति, यदा यदा भूमौ तृणानि भवन्ति तद् एकं दीर्घाकारस्य एकमस्ति, तदुपयुज्य तृणानां कर्तनं कुर्वन्ति। तस्य हिंदी भाषायां खुर्पा इत्यादिकं वदति। तद् एतदुपयुज्य तत्र तृणानां कर्तनं कुर्वन्ति। तस्य नाम अस्ति स्तम्भघ्नः इति। तर्हि तत्र स्तम्भसु इति भवति। स्तम्भशब्दः उपपदमस्ति। स्तम्भः सु हन् धातु इति तस्य प्रक्रिया भवति। हन् धातोः विषयः प्रथमवारम् एकैकं रूपं पश्यामः वयं। तत्र प्रथमं सर्वत्र स्तम्भ इति उपपदं तु अस्ति एव। स्तम्भ अनन्तरं तत्र सुप्रत्ययः तस्य अस्ति। तदनन्तरं हन् धातोः प्रथमं वयं किं कुर्मः? स्तम्भे कच इति सूत्रेण कप् प्रत्ययः भवति। कप् प्रत्ययः भवति चेत् तत्र कप् प्रत्ययः भवति चेत् अकारः भवति, कित् भवति, तत्र अकारादेशः अकारः भवति, तस्य लोपः भवति। क इति प्रत्ययः अस्ति इति दर्शयितुम् अहं क लिखितवान्, अन्यथा कप् प्रत्ययेपि भवति अकारः एव, तेन खञ् प्रत्ययेपि अकारः एव भवति। अत्र विशेषतया कप् प्रत्ययः भवति इति
तत्र दर्शयितुं हनुधातु। यदि तत्र कित् अस्ति अयं प्रत्ययः कित् अस्ति इति कृत्वा तत्र किं भवति उपधाभूत अकारस्य लोपः भवति। तत्र किं भवति इदानीं पश्यामः हकारस्य तत्र एक प्रथमं किं रूपं करणीयं स्तम्भघ्नः रैट् स्तम्भघ्नः इति भवति। स्तम्भघ्नः इत्यत्र इदानीं प्रथम एकवचनं रैट् स्तम्भसु हनका तत्र किं भवति उपधाभूत अकारस्य लोपः भवति रैट्। तर्हि किं भवति उपधाभूत किमस्ति सूत्रं गम हन जन खन खसां लोपः किनित्यनङि इति एकं सूत्रमस्ति। एतेन सूत्रेण तत्र अकारस्य लोपः भवति। तत्र खन आदेशः अस्ति एव खन आदेशेन खन आदेशः भवति एकवारम् एकं सूत्रं दर्शयामि अहम् एतत् सूत्रं पूर्वं बहुवारं चर्चितम् अस्माभिः गम हन जन खन खसां लोपः क्नित्यनङि इति अस्ति। गम हन जन खन खस एतेषां धातूनाम् उपधावर्णस्य अजादौ कित् ङित् प्रत्यये परे तत्र लोपः भवति इति। परन्तु अङ् प्रत्यये परे न भवति इत्यपि उक्तं तत्र। तर्हि तत्र एवम् एतेन सूत्रेण तत्र उपधाभूतस्य अकारस्य लोपः भवति। तर्हि तत्र किं भवति यदा खन आदेशः भवति चेदपि तत्र ककारः हकारः अस्ति एव स्थानिवद् आदेशु इति तत्र उपधाभूतस्य अकारस्य लोपः। एकक्षणं न अत्र विकल्पेन खनादेशे द्वितीयं रूपम् एकक्षणम् इदानीं हकार दीर्घमस्ति किञ्चित् स्तम्भ सु ह इति भवति उपधाकारस्य लोपे न अनन्तरम् आ पुनः किं भवति स्तम्भ सु हो हन्तेर्निन्नेषु इति सूत्रेण तत्र हकारस्य स्थाने कुत्वे एवं भवति स्तम्भघ्न इति भवति रूपं स्तम्भघ्न। यदा तत्र एवमस्ति वयं जानीमः अत्र अत्र पुनः समासः भवति। समासः भवति चेत् समासानन्तरं तत्र सुपो धातु प्रातिपदिकयोः इति तत्र तस्य लोपः भवति। एतत् अत्र वस्तुतः घ्न इत्यनन्तरं सुप्रत्ययः अत्रापि अस्ति तदा घ्नः इति भवति। एतानि द्वयोरपि प्रत्ययोः लोपः भवति समासे। तस्मात् किं भवति स्तम्भ न इति भवति स्तम्भघ्न इति भवति इति प्रथमं रूपं भवति स्तम्भघ्न इति भवति। कर्णसुबोधातु प्रातिपदिकयोः इति समासोत्तरं तत्र प्रत्ययानां लोपः सुप प्रत्ययानां लोपः एवं स्तम्भघ्नः इति रूपं भवति। तत्र प्रथमं रूपम् एतत् भवति। अपरं द्वितीयं रूपं किं भवति स्तम्भघ्न इति तत्र स्तम्भघ्नः इति भवति। अप्पु प्रत्ययपक्षे तु किं भवति स्तम्भ अप्पु प्रत्ययपक्षे खन आदेशः भवति इति उक्तं सूत्रे। पक्षे खनादेशः इति अर्थात् पक्षे इत्युक्ते अप्पु पक्षे अप्पु प्रत्यये तत्र किं भवति स्तम्भ खन आ तत्र अप्पु प्रत्ययः एतद् भवति। तर्हि तत्र खन इत्यस्य स्थाने खन आदेशः भवति स्तम्भ खन इति भवति खन इति भवति अर्थात् स्तम्भ
घन इति भवति। स्तम्भघन इति भवति। सुप्रत्ययरुक्ते विसर्गे स्तम्भघनः इति द्वितीयं रूपं भवति। एतत् द्वितीयं रूपमस्ति। तृतीयं रूपं किमस्ति तस्य? तत्र स्तम्भघातः इति। तद् वयं जानीमः। खञ्जप्रत्ययः भवति। खञ्जप्रत्ययः भवति चेत् किं भवति? स्तम्भ अन अनन्तरं खञ्जप्रत्ययः। तर्हि तृतीयं रूपं भवति। एवं खञ्जप्रत्ययः भवति इति तृतीयं रूपं। बुद्ध्या लिखितवान्। तत्र खञ्जप्रत्ययः भवति चेत् अतः उपधायाः इति वृद्धिः भवति। तर्हि स्तम्भ न इति भवति। अतौ उपधायाः इति दीर्घः तत्र वृद्धिः भवति। आन् इति भवति। आ स्तम्भ होहन्तेर्निन्नेषु इति कुत्वं। तर्हि खा न आ इति भवति। स्तम्भ घा इति भवति। अनन्तरं किं भवति? तत्र वयं दृष्टवन्तः वयं हनस्तो अचिन्नलोः इति सूत्रेण तत्र नकारस्य स्थाने तकारादेशः। स्तम्भघात इति सुप्रत्ययरुक्ते विसर्गे स्तम्भघातः इति रूपं भवति। तर्हि इदानीं भवन्तः रूपत्रयमपि इदानीं दृष्टवन्तः। स्तम्भघ्नः, स्तम्भघनः, स्तम्भघातः इति रूपत्रयम् अत्र निष्पद्यते इति अस्ति। अर्थात् प्रथमं कप्रत्ययपक्षे स्तम्भघ्नः इति रूपम्, एतत् अप्प्रत्ययपक्षे स्तम्भघनः इति रूपम्, अनन्तरं खञ्जपक्षे स्तम्भघातः इति रूपं भवति इति। एवम् अत्र रूपत्रयम् अनेन सूत्रेण एतस्य विधीयते इति। स्तम्भे कच इति अस्ति। तत्र वयं पश्यामः करणे इत्येव तत्र स्तम्भघातः इति। एतावत् तस्य विवरणमस्ति। इदानीं तावदेव तस्मिन् विषये वक्तव्यमस्ति। एतावत् एतस्य सूत्रस्य विवरणं स्तम्भे कच इति। स्तम्भ उपपदे हन्तेः करणे कः स्यात् अप् च पक्षे घनादेशश्च स्तम्भघ्नः स्तम्भघनः कर्ण इत्येव स्तम्भघातः इति अस्ति। परौघः इति अस्ति अग्रिमं सूत्रं। परौघः परौघः इत्यत्र परौहन्तेः अप् स्यात् करणे घशब्दश्च आदेशः इति। परिखः इति शब्दव्युत्पत्ति दर्शयति। परिखः इति आयुधविशेषः। परिखः इति कश्चन आयुधविशेषः। परितः परिहन्यते अनेन इति परिखः इति। तत्र चतुर्षु भागेषु अपि तस्य द्वारा यदा आयुधविशेषः यदा उपयोक्तुं शक्यते इति तादृश कश्चन आयुधविशेषः अस्ति परिखः इति तस्य नाम। तर्हि तस्मिन् अर्थे परौघः इति अस्ति। परौघः सूत्रं पश्यतु। परौघः इति परौ अनन्तरं खः इति अस्ति। करणे अप् हनः इति तत्र एवम् अस्ति। परौघः इति करणे अप् हनः कृत् इति अनुवर्तते। यथा पूर्वमस्ति तेन कारणेन बहुविवरणस्य आवश्यकता नास्ति। करणार्थे अप् प्रत्ययः भवति हन् धातोः कृत्, तस्य कृत् संज्ञा। एतत् सर्वं यथा पूर्वं। करणे हनः इत्येव। परिशब्दे उपपदे हन्तेः धातोः
अप् प्रत्ययः अन्तेः इति लिखितमस्ति मुद्रणदोषः परिशब्दे उपपदे हन्तेः धातोः अप् प्रत्ययः भवति करणे कारके खशब्दश्च आदेशः इति भवति हकारस्य तत्र हनु धातोः स्थाने ख इति आदेशः भवति हनु धातोः स्थाने ख इति आदेशः परिहन्यते अनेन इति परिखः इति तत्र रूपं भवति परिहन्यते अनेन इति परिखः परौ हन्तेः अप्स्यात् करणे करणार्थे खशब्दश्च आदेशः परिहन्यते अनेन इति परिखः करणे हन इति अपिति च अनुवर्तते तदाह परौ हन्तेः इति परेश्च खाङ्कयोः इति तत्र रेफस्य लकारादेशः अपि भवति इति तत्र न परेश्च खाङ्कयोः इति अग्रिमसूत्रमस्ति अग्रिमसूत्रे तदा तस्मिन् समये वदामि इदानीं किं भवति इति प्रक्रियां पश्यामः वयं परि इति अस्ति परि इति उपसर्गपूर्वक हन धातु परि उपशब्द उपपदमस्ति परि अनन्तरं हन हन अनन्तरं तस्मात् कप्पु प्रत्ययः भवति अप् प्रत्ययः भवति चेत् आ तर्हि परि अनन्तरं किं भवति हन धातोः स्थाने कः आदेशः भवति इति उक्तं ख आदेशः भवति इति उक्तं परौ खः इति अप् प्रत्ययः ख आदेशः भवति हन धातोः स्थाने ख आदेशः भवति तर्हि परिखा इति भवति तत्र परिखा इति भवति परिखा इति भूत्वा तत्र सुप्रत्ययरुक्ते विसर्गे परिखः इति तत्र रूपं भवति इति तत्र एकमस्ति परिखन्यते इति परि शब्दे उपपदे हन्तेः धातोः अप् प्रत्ययः भवति करणे कारके खशब्दश्च अन्दादेशः इति तत्र भवति हन इति भवति तस्य हनः इति तत्र खशब्दश्च आदेशः भवति इति अस्ति तत्र धातोः स्थाने घ इति आदेशः भवति ख प्लस् अ घ इति खकारादेशः इत्युक्ते तत्र एवं भवति परि धातोः स्थाने कः आदेशः भवति खकारादेशः इति एवं भवति हलन्त अस्ति खलु तत्र अनन्तरं तर्हि परिखा इति परिखा एवं रूपं भवति तस्मात् सुप्रत्ययरुक्ते विसर्गे परिखः इति रूपं भवति परिखः इति तत्र भवति अग्रे पश्यामः वयं अग्रिमं सूत्रमस्ति परेश्च खाङ्कयोः इति अग्रिमं सूत्रम् परेश्च खाङ्कयोः इति अनुधातोः विषये बहूनि सूत्राणि सन्ति अनन्तरं कारणं तत्र भिन्न बहूनि रूपाणि सन्ति प्रयोगे तेन कारणेन बहूनि सूत्राणि तत्र सन्ति परेश्च खाङ्कयोः इति अग्रिमं सूत्रम् तत्र किमस्ति परेः रेफस्य लो वा स्यात् तत्र खशब्दे अङ्गशब्दे च इति आनुषङ्गिकं सूत्रम् अष्टमाध्यायस्य सूत्रमस्ति एतत् कारणं क्रमः परिवर्तितः 334 आसीत् अस्माकं पूर्वसूत्रम् इदानीम् अत्र वयं 8 to 22 इति सूत्रसङ्ख्या अष्टमाध्यायस्य द्वितीयपादस्य सूत्रमिदम् आनुषङ्गिकं सूत्रं तत्र किमस्ति परिखः इत्यपि रूपमस्ति पलिखः इत्यपि रूपमस्ति परेः रेफस्य लकारः वा स्यात् खशब्दे अङ्कशब्दे च परे इति कश्चन नियमः परि तस्मात् यदि खशब्दः परे भवति चेत् रेफस्य स्थाने लकारादेशः भवति लकारादेशः कुत्र कुत्र घशब्दे परे अङ्गशब्दे च परे तस्मादेव पर्यङ्गः इत्यपि शब्दः अस्ति पल्यङ्गः इत्यपि शब्दः अस्ति पर्यङ्गः इत्यपि रूपमस्ति
पल्यङ्गः इत्यपि रूपमस्ति। यदा दिवान् इति अर्थे पर्यङ्गः इति शब्दः अस्ति खलु, पर्यङ्गः अपि पल्यङ्गः अपि, कारणम् अङ्गशब्दः परे अस्ति। अङ्गशब्दः परे अस्ति चेत् परि इत्यस्य रेफस्य स्थाने लकारादेशः भवति। पल्यङ्गः। परिखः इति परि, तस्मात् खशब्दे परे रेफस्य स्थाने लकारादेशः पालिखः इति प्रयोगः। तर्हि तत्र रूपद्वयं, परिखः इत्यपि रूपमस्ति, पालिखः इत्यपि रूपमस्ति। एवं तत्र परेः रेफस्य लोपः वा स्यात् खशब्दे अङ्गशब्दे च इति पालिखः परिखः इति अस्ति। पर्यङ्कः पल्यङ्कः इति अस्ति। सूत्रे खशब्दः प्रयुक्तः। खशब्दः कृत्रिमः खशब्दः अपि अस्ति, अकृत्रिमः खशब्दः अपि अस्ति। इत्युक्ते तरप् तमपौ खः इति सूत्रेण तरप् शब्दस्य तमप् शब्दस्य च घसंज्ञा विधीयते। तत् कृत्रिमः अस्ति। यत्र प्रत्ययः विधीयते तत्र तत्र किं भवति, कृत्रिमः भवति। अनन्तरं घ इति लोके तत्र तत्र प्रयोगः भवति, ख प्रत्ययः इति परिख इत्यत्र विद्यमानः ख प्रत्ययः, ख शब्दः, सः भिन्नः अस्ति। तर्हि सूत्रे परेश्च खाङ्गयोः इति सूत्रे घ इति दृश्यते, तद् वस्तुतः कृत्रिम घ संज्ञा अस्ति वा अथवा अकृत्रिम घ इति वर्णः अस्ति वा इति प्रश्नः। तरप्तमपौ खः इति अस्ति चेत् अत्र तरप्तम विषयः एव नास्ति, तस्मात् तु रकारस्य रेफस्य स्थाने लकारादेशः तु न भवति, कारण अत्र तरपु वा तमपु वा प्रत्ययः नास्ति। तर्हि घ प्रत्ययः तरप्तमपौ घसंज्ञा स्वीकरणीया वा इति। तर्हि आचार्यः तत्र वदति, इह इह तरप्तमपौ खः इति कृत्रिमस्य न ग्रहणं व्याख्यानात् इति उक्तम्। अत्र कृत्रिमस्य खप्रत्यय खसंज्ञकस्य ग्रहणं न करणीयम् इति कथं ज्ञायते? व्याख्यानात्। व्याख्यानतो विशेषप्रतिपत्ति, व्याख्यानतः विशेषप्रतिपत्ति भवति। तत्र व्याख्यानात् अस्माभिः ज्ञातव्यम्, अत्र कः ख इति कृत्रिम तरप्तमपौ ख इति नास्ति। कुत्र भाष्यव्याख्याने तथा अन्येषाम् आचार्याणां व्याख्यानेषु च एतत् एवं स्वीकृतमस्ति। अत्र ख प्रत्यय, अत्र ख इति कृत्रिम ख नास्ति। इत्युक्ते तत्र तरप्तमपौ ख इति ख नास्ति, परिख इत्यादिषु यदा यः घकारः भवति स एव स्वीकरणीयः, न तु कृत्रिमः खसंज्ञकः इति। तदर्थमेव इह तरप्तमपौ खः इति कृत्रिमस्य न ग्रहणम् इति वाक्यम्। इति ग्रहणं व्याख्यानात् इति। इह तरप्तमपौ खः इति कृत्रिमस्य न ग्रहणं व्याख्यानात् इति तत्र तस्य विवरणं दत्तमस्ति। एतावदेव तस्य विषये वक्तव्यमस्ति। परेश्च खाङ्गयोः इति तत्र सूत्रमस्ति। अग्रे गच्छामः। उपघ्न आश्रये इति अग्रिमं सूत्रम्। इदानीं पुनः तृतीयाध्यायस्य तृतीयपादं वयं प्रत्यागच्छामः। तत्र सूत्रमस्ति उपघ्न आश्रये इति अग्रिमं सूत्रम्। उपघ्न आश्रये। पश्यतु, तत्र तस्य विवरणं पश्यामः। उपघ्न आश्रये, उपपूर्वात् हन्तेः इति अर्थः। उपपूर्वात् हन्तेः अप् स्यात्, उपधा लोपश्च आश्रये इति अर्थः। आश्रयशब्दस्य आश्रयशब्देन सामीप्यं लक्ष्यते।
आश्रय शब्देन सामीप्यं लक्ष्यते। उपपूर्वात् हन्तेः अप् स्यात् उपधालोपश्च इति उक्तम्। तत्र एवं सूत्रं पश्यामः एकवारं। तत्र उपघ्न आश्रये इति, उपघ्नः इति प्रथमान्तं पदम्, आश्रये इति सप्तम्यन्तं पदम्। उपघ्नः इति प्रथमान्तं पदम्, आश्रये इति सप्तम्यन्तं पदम्। अप् इति अनुवर्तते, हनः इति अनुवर्तते, कृत् इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरि च कारके संज्ञायाम् इत्यादि सर्वं तत्र यथा पूर्वम् अधिकारः। तत्र किमस्ति? उपघ्न इति अस्ति। उपपूर्वात् हन्तेः, उपपूर्वात् हन्तेः अप् प्रत्ययः भवति। उपधालोपश्च निपात्यते आश्रये अभिधेये। आश्रये शब्दः सामीप्यं प्रत्यासक्तिं वा निर्लक्षयति इत्यर्थः। सामीप्यं दर्शयति। पर्वतोपघ्नः, पर्वतोपघ्नः इति शब्दः प्रयोगः। पर्वतेन उपहन्यते सामीप्येन गम्यते इति पर्वतोपघ्नः। पर्वतस्य समीपप्रदेशः सामीप्यं दर्शयति। पर्वतेन उपहन्यते सामीप्येन गम्यते। उपहन्यते इत्युक्ते सामीप्येन गम्यते इति पर्वतोपघ्नः। उपसर्गपूर्वक हनु धातु, उपसर्गपूर्वक हनु धातोः अयं शब्दः। उप इति भवति, हन् भवति, कप् प्रत्ययः भवति। अत्र किं किम् उक्तं? तत्र उपपूर्वात् हन्तेः अप् स्यात् उपधालोपश्च, उपधालोपः भवति। उपधालोपः भवति चेत् तत्र उपधालोपस्य उपधाकारस्य लोपः भवति। तर्हि उप न अनन्तरम् आ ओहन्तेर्निन्नेषु इति कुत्वं भवति। तर्हि किं भवति? घ्न इति भवति। उपघ्न इति, घ्न आ घ्न इति मिलित्वा अहं लिखितवान्। तत्र उपघ्न इति तत्र प्रातिपदिकं भवति। सुप्रत्ययरुक्ते विसर्गे उपघ्नः इति तत्र रूपं भवति। उपघ्नः। पर्वतेन उपहन्यते सामीप्येन गम्यते इति पर्वतोपघ्नः इति सिद्धान्तकौमुद्यां दत्तमस्ति। तत्र पश्यतु, पर्वतेन उपहन्यते सामीप्येन गम्यते इति पर्वतोपघ्नः, पर्वतस्य समीपप्रदेशः इति तदर्थान्ते पर्वतोपघ्नः इति अस्ति। अत्र इतोपि एकं सूत्रम्, इतोपि द्वित्रिसूत्राणि सन्ति हन् धातोः विषये। तदनन्तरं पुनः अग्रे पुनः तस्य सूत्रद्वयम् इतोपि अस्ति। तदनन्तरं पुनः अन्यधातूनां विषये प्रयोगः। संगोद्धौ गणप्रशंसयोः इति अग्रिमं सूत्रम्। संघश्च उद्घश्च, उद्घश्च संघश्च उद्घश्च तयोः इतरेतरयोगद्वन्द्वः संघोद्घौ इति। संघश्च उद्घश्च संघोद्घौ इति। गणप्रशंसयोः अर्थः गणे अर्थे गम्यमाने, भावार्थे, अनन्तरं प्रशंसार्थे गम्यमाने, संज्ञे अर्थे गम्यमाने, संघार्थे गम्यमाने भावार्थे, प्रशंसार्थे गम्यमाने कर्मार्थे च क्रमशः समपूर्वक अनन्तरम् उत्पूर्वक
हन् धातोः अप्पु प्रत्ययः भवति, धातोः तत्र स्थाने खकारादेशः निपातनं भवति। तत्र विषयद्वयम् उक्तमस्ति। अर्थः अपि द्वयम्, संघ गणार्थे प्रशंसार्थे च। गणार्थे प्रशंसार्थे च समुदोः उपपतयोः हन्तेः। संघार्थे संघार्थे एकक्षणम् तत्र समुदोः उपपदयोः हन्तेः धातोः अप् प्रत्ययः भवति। तत्र उक्तं तदेव, तत्र टिलोपः खत्वं च निपात्यते, यथासंख्यं गणे अभिधेये प्रशंसायां गम्यमानायाम् इति अस्ति। समुदोः इति गणार्थे गम्यमाने, गणः इत्यर्थः भवति चेत् सम पूर्वक हन् धातोः अप् प्रत्ययः भवति। तत्र धातोः खकार आदेशः अपि भवति इति अस्ति। तदनन्तरं प्रशंसार्थे गम्यमानेपि एवमेवं भवति। उत उपसर्गपूर्वक हन् धातोः अप् प्रत्ययः भवति, तत्रापि धातोः स्थाने खकारादेशः भवति इति अस्ति। संहननं संघः इति अस्ति। संहननं संघः सिद्धान्तकौमुद्यां विशेषतया अर्थः दत्तः नास्ति। अत्र पश्यामः। यदा पश्यतु, यथासंख्यम् अन्वयः गणे संघ इति प्रशंसायाम् उद्घ इति निपात्यते इत्यर्थः। वस्तुतः निपातनमस्ति अत्र। सम उत अनयोः उपपदयोः हन्तेः अप् प्रत्ययः भवति, टिलोप खत्वं च निपात्यते इति अस्ति। टिलोपः खत्वं च निपात्यते इति अस्ति। पश्यामः वयं कथं भवति इति। संहननम् इति मेलनम् इत्यर्थः। संहननम् इति संघः इति। संघशब्दः प्रसिद्धः अस्ति, संघं शरणं गच्छामि इत्यादि। सम् इति अस्ति उपसर्गः। सम् उपसर्गपूर्वक अन् धातु तस्मात् अप् प्रत्ययः इति अस्ति। इदानीम् अनेन सूत्रेण तत्र टिलोपः निपात्यते, हकारस्य स्थाने खकारः अपि निपात्यते। तर्हि सम घ इति भवति। कारणं तत्र टिलोपः जातः, अन् इति गतः, तदनन्तरं पुनः अत्र हकारस्य स्थाने खकारादेशः। तर्हि इदानीं तत्र परसवर्णत्वं भवति। तर्हि तत्र संघ इति भवति। संघ इति भवति। तत्र एकक्षणं मुद्रणाय किञ्चित् निमिषं अनन्तरं सम ख इति अभवत्, संघ इति भवति। अनन्तरं ङकारः भवति खलु। इदानीं तत्र ङकारः भवति। ङकारः भवति चेत् एवं भवति, संघ इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे संघः इति भवति। संघः इति संहननम् इति गणः इत्यर्थे भवति।
अन्यत् उदाहरणमस्ति उद्घन्यते उत्कृष्टो ज्ञायते इति प्रशंसा उद्घन्यते इति उद्घन्यते उत्कृष्टो ज्ञायते इति उद्घः उत्कृष्टः ज्ञायते इति उद्घः तत्रापि एवमेवं भवति उद्घः इति भवति उत उपसर्गपूर्वक हन् धातुः उपसर्गपूर्वक हन् धातु भवति अनन्तरं एवं भवति इत्युक्ते उद्घन्यते उद्घः इत्युक्ते उत्कृष्टः ज्ञायते इत्यर्थः उत्कृष्टः ज्ञायते इत्यर्थः अत्रापि एवमेवं भवति तत्र उत् भवति टिलोपः हकारस्य टिलोपः भवति अन् इत्यस्य लोपः भवति ह आ ह ककारादेशः एवं भवति उत्त ख इति भवति उत्त ख इति भवति तत्र जस्त्वं भवति चेत् किं भवति उद्घ इति भवति तस्मात् सुप्रत्ययरुक्ते विसर्गे उद्घः इति भवति तत्र कर्मणि उत्कृष्टः ज्ञायते इति उद्घः उद्घन्यते इति तत्र विवरणं दत्तमस्ति तत्र एवमस्ति पश्यतु तत्र ज्ञानार्थकमपि कथं भवति इति एकः विषयः अस्ति अत्र अर्थात् हन् धातुः अस्ति खलु हन् धातुः अस्ति इति कृत्वा तत्र हन् धातोः कथं तत्र ज्ञायते इति अर्थः भवति अर्थात् कथम् उद्घः इति अर्थात् उत्कृष्टो ज्ञायते इति एवं कथं तस्य अर्थः भवति इति एकः प्रश्नः अस्ति तस्य उत्तरं तत्र दत्तमस्ति गत्यर्थानां बुद्ध्यर्थत्वात् हन्तिः ज्ञाने इति तत्र एवमस्ति हन् धातोः अर्थः कः अस्ति हन् धातोः अर्थः अस्ति हनहिंसागत्योः इति धातुः हनहिंसागत्योः इति धातुः आचार्यः किञ्चित् तत्र वलनं कृत्वा आनयति तत्र किञ्चित् एवम् अर्थनिष्कासनं प्रचलति कथमस्ति इति पश्यतु हन् धातोः अर्थः हिंसा अनन्तरं गति एवमस्ति तत्र ये गत्यर्थाः धातवः भवन्ति ते बुद्ध्यर्थाः अपि भवन्ति इति कश्चन नियमः अस्ति गत्यर्थानां बुद्ध्यर्थत्वात् इति तत्र उक्तमस्ति ये गत्यर्थाः ते बुद्ध्यर्थाः इति कश्चन वाक्यम् अस्ति तदाधारेण तदेव गत्यर्थानाम् इति तत्र सर्वे गत्यर्थाः ज्ञानार्थाः इति न्यायः अस्ति पश्यतु सर्वे गत्यर्थाः ज्ञानार्थाः इति न्यायात् तर्हि अत्र हन् धातोः गति अर्थः अस्ति गति अर्थः अस्ति चेत् तस्य किं भवति गति अर्थः भवति गत्यर्थस्य ज्ञानार्थकत्वम् अपि अस्ति इति कृत्वा अत्र उद्घन्यते उत्कृष्टो ज्ञायते इति ज्ञानार्थः अत्र हन् धातोः भवति इति तस्य विवरणं तत्र दत्तमस्ति गत्यर्थानां बुद्ध्यर्थत्वात् हन्तिर्ज्ञाने इति एतावत्पर्यन्तं तस्य अस्ति तावत् उक्त्वा वयम् अत्र तिष्ठामः काचित् सूचना अस्ति तदहं यदा शान्तिमन्त्रोत्तरं कथयामि भवतः कृपया किञ्चित् कालं तिष्ठन्तु प्रार्थना शान्तिमन्त्रेण अलङ्कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः।